ब्रह्मणे कविं कवीनां ब्रह्मसुरस्वं ज्येष्ठाय ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोद्भस्य साधनं गणाधिपतये नमः। प्रार्थनापूर्वकनमस्कारान् समर्पयामि। भद्रं कर्णेभिः शृणुयामदेवाः भद्रं वस्यमाक्षपरित्राः स्थिरैरङ्गैः स्पष्टवान्दस्तनूभिः व्यसेनदेवैः तन्दायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षरिष्णेः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः। ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्तमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं अर्धं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवाद्धातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवचोर्ध्वात्तात् अवदक्षिणात्तात् अवोत्तरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वं जायते सर्वं जगदिदं तत्त्वं स्तिष्ठति सर्वं जगदिदं त्वयि भविष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आत्मदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वां मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूद्भुवस्वरं गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्द्रहस्तं तारेणार्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारमध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहितासन्धिः सैषा गणेश विद्या गणकऋषिः निचुरुद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं वाचमङ्कुशधारिणम् अर्धं च वरदहस्ते बिभ्राणं वशरध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुभूषितं भक्तानुकम्पनं देवं जगत्कारणमुच्चितम् आविर्भूतिं च दृष्ट्या पुरुषात् परम् एवं ध्यायसयन्त्यं योगी योगिनाम्बरः। नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशनैर्वलदाय श्रीवरदमूर्तये नमो नमः। भाद्रान्तरातु ॐ शान्तिः शान्तिः शान्तिः। ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तमाविद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ अधः पुरुषः वै नारायणो कामयत प्रजा सृजयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणाद्वासादित्या रुद्रावसवः सर्वाणि छन्दागुंसि नारायणदेवस्मत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते। ॐ अधनित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः या वा पृथिव्यौ च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण ये वेदगं सर्वं यद्भूतं यच्च भव्यं निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः सिद्धो देव एको नारायणः न द्वितीयो अस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति। ओमित्यग्रे व्याहरेतु नम इति पश्चात् नारायणेत्युपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायण इति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरपदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपप्रवः सर्वमायुरेति विन्दते प्राजापत्यगुं रायस्पोषं गौपत्यं ततोऽमृतत्वं स्नुते ततोऽमृतत्वं स्नुत इति एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति तानेकधा समहरत्तदेकदोमिति यमुक्तमुच्यते योगिजन्मसंसारबन्धनात्। ॐ नमो नारायणायेति मन्त्रवासकः वैकुण्ठभुवनलोके गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनं तस्माद्दिवान्दान्मात्रं ब्रह्मण्यो देवकीपुत्रो ब्रह्मण्यो मधुसूदनं सर्वभूतस्थमेकं नारायणं कारणरूपमकारपरब्रह्मं
एतदधर्वशिरो धीयते प्रातरधीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति माध्यनिन्दमादित्याधुकमाधीयानः पंचपातको विपातकाः प्रमुच्यन्ते सर्ववेदपारायणपुण्यं लभते नारायणसायुज्यमवाप्नोति नारायणसायुज्यमवाप्नोति य एवं वेद इत्युपनिषदु सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधेतमस्तमाविद्विषावहै ओम शान्ति शान्ति शान्तिः गणाधिपतये नमः। ओपचाराय समर्पयामि।